आज यहाँहरूलाई आज नारद जयन्तीको पावन अवसर पनि भएको हुनाले श्री गोपाल सहस्रनाम पाठ मैले आज यहाँहरूलाई श्रवण गराउनेछु। भगवान श्रीकृष्णका 1008वटा नाम। यो बिहानमा सुन्यो भने त गजब हुन्छ, साँझ सुत्ने बेलामा सुन्यो भने झनै राम्रो हुन्छ। यसको महत्त्वको विषयमा मैले पछि बताउने पनि छु समय रह्यो भने। गोपाल सहस्रनाम यसको महत्त्वको विषयमा भगवान शङ्करले माता पार्वतीलाई बताउनु भएको छ। गोपनीयम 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 प्रयत्न त, यसलाई गोप्य राख्नु है, कसैलाई पनि नभन्नु भनेर भगवान शङ्करले माता पार्वतीलाई बताउँदै यो गोपाल सहस्रनामको महत्त्वको विषयमा चर्चा गर्नुहुन्छ। र गोपाल सहस्रनाम नियमित रूपमा श्रवण गर्न पनि सकियोस्, यसको लागि यहाँहरू नियमित रूपमा गोपाल सहस्रनाम रेकर्ड सुन्दा पनि हुन्छ। सकेसम्म पढ्ने नत्र भने पढ्न सकिँदैन भने पनि श्रवण गर्ने, नियमित सुन्ने काम गरौँ। अंश श्री गोपाल सहस्रनाम स्तोत्र मन्त्रस्य नारदर्षिः अनुष्टुप छन्दः श्री गोपालो देवता कामो बीजं माया शक्ति चन्द्रकीलकं श्रीकृष्णचन्द्र भक्तिरूप फलप्राप्तये श्री गोपाल सहस्रनाम जपे विनियोगः अथ ओम ऐं ह्रीं क्लीं बीजं ह्रीं श्रीं शक्तिः वृन्दावन निवास कीलकं श्री राधा प्रियं परं ब्रह्मेति मंत्रः धर्मादि चतुर्विध पुरुषार्थ सिद्धये पाठे विनियोगः। ओम क्लां अंगुष्ठाभ्यां नमः, ओम क्लीं तर्जनीभ्यां नमः, ओम क्लूं मध्यमाभ्यां नमः, ओम क्लौं अनामिकाभ्यां नमः, ओम क्लौं कनिष्ठिकाभ्यां नमः, ओम क्लः करतलकृष्टाभ्यां नमः, ओम क्लां हृदयाय नमः, क्लीं शिरसे स्वाहा, क्लूं शिखायै पशट, क्लीं कवचाय हुम, ओम क्लौं नेत्रत्राय वौषट, ओम क्लः अस्त्राय फट ध्यानम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमाकुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरिप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्ष पुण्डरीभेत्ता महामारिविनाशनः शिवः शिवतमोभेत्ता बालारातिप्रपूजकः कुमारी वरदानी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् महापतिः प्रतिराजः वृन्दापतिः कुलग्रामी
तामि ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायणसनीदोऽयं रामी रामः श्रियः पतिः सर्वरः सर्वरे सर्वः सर्वत्र शुभदायकः राधाराधितो राधि राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधा मोहनतत्परः राधावशीकरो राधा हृदयाम्बुसत्पदः राधालिङ्गनसम्मोहो राधा नर्तनकौतुकः राधा संजातसम्प्रीति राधा कामफलप्रदः वृन्दापतिः कोकनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथे रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोधो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपी करुणानिधिः कोलाहलो हलेहाली एली हलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वरुणिप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलि नीलाम्बरो रोहिणीयो जरासन्दवधो मलः नागो नवाम्बो विरुधो वीरः वरदो बलि कुपथो विजयी विद्वान् शिपिभिष्टः सनातनः परशुरामवचोग्राही वरग्राही श्रीगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी शस्त्राता जराव्याधिविधातकः द्वारकावासतत्त्वज्ञो होतासनवरप्रदः यमुनावेगसंहारी नीलाम्बरधर प्रभुः विभूसरासनोधन्वी गणेशो गणनायकः लक्ष्मणो लक्षो रक्षो वंशविनाशनः वामनो वमनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमोक्तिदः उलूखली महामानि धामबद्धाह्वयि समे भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोहि वृषासुरविधातकः अगासुरविनाशी च पोतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामहिः अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकासु वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमला वाञ्छितप्रदः कमलाक्षश्च कमलामुखलोलुपः कमलावरदारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारिचक्षुभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो बारेधिवन्दनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिकुलः केशिकंसवधो मरः माधवो मधुहा माध्वी माध्विको माधवो मधुः मुञ्चाटवीगाहमानो धेनुकार्यर्जरात्मजः वंशीवटविहारी च धन गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्कः तृणावर्तकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गौरीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामकामारि भक्तोऽयं पुराणपुरुषः कविः नारदो दिवलो भीमो बालो बालमुखाम्बुजः अम्बुजब्रह्मसाक्षी च योगिदत्तवरो मुनिः वृषभः पर्वतो ग्रामो नदीपवनपल्लवः पद्मनाभः सुरज्येष्ठो ब्रह्मरुद्रो हि भूषितः गणनां त्राणकर्ता च गणेशो ग्रहिलो ग्रहिः गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरे भ्रमरः कुन्तले कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो ग्रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मिणीप्राणनाथश्च सत्यभामाप्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामुको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशे शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामसौभाढ्यो जालन्धरविनाशनः सूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहा वह्निश्च बाडवो बडबाणलः दैत्यरविनाशी च गरुडो गरुडाग्रजः
गोपीनाथो महीनाथो वृन्दानाथो वरोदकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयोस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो अमृतमयो योगिनी पल्लवः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपतिः वंशी वंशधरो लोको विलोको मोहनासनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गले लाङ्गुलाश्रयः पार्धः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो बालनो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वाचारण्यसंभोगी शेषनागफणालयः कामः श्यामः सुखस्त्रिदः श्रीपतिः श्रीनिधिकृतिः हरिर्हरो नरो नारो नरोत्तम ईशुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विदुर्धाता भ्राता क्रूरप्रायणः रुलम्बी च हयग्रीवो बाणराजनाश्रयः वनं वनिवनाध्यक्षो महावन्द्यो महामुनिः समन्तकमणिप्राज्ञो विज्ञो विघ्नविधातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धि वर्धिन्य सुमुखप्रियः वर्धितो वृद्धको वृद्ध्यो वृन्दारकजनप्रियः गोपालरमणीभर्ता साम्बकुष्ठविनाशनः रुक्मिणीहरणप्रेम परिमिचन्द्राबलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामिसदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादिमादनकः किलिः मिलिहिरि गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी साखी बटः पिप्पलकः कृति मृत्सः कालहर्ता च यशोदा यशयैव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्नासनः सहस्रांशुर्महाभानुर्वीरबाहुर्मोदधिः समुद्रोब्धिरकुपारः पारावार सरित्पतिः गोकुलानन्दकारे च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनोर्धरः पर्वतः पर्वताकारो गयोगियो द्विजप्रियः कमलाश्वतरो रामो रामायण प्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी सासे सर्वी गर्वी गर्वी तलोचनः मुरारी लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः पंसुली पांसुली पांसु पाण्डुरर्जुनपल्लवः ललितास्तन्द्रिका मालिमालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारिणि हन्ता च सुधासिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्रचैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निरावासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः
कलाक्षयः सर्वज्ञः कमलारूप तत्परः ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणि सुविक्रमः अनिरुद्धश्चक्ररथः सारङ्गपाणि चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणवर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारिर्निकेसरी पितामहो गुरुः साक्षात् प्रतिगात्मा सदाशिवः अप्रमेयः प्रभु प्राज्ञो प्रतर्क्य स्वप्नवर्धनः अप्रमेयः प्रभु प्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्योमान्य वो भावो धीरशान्तो जगद्गुरुः अन्तर्यामी सरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धि सैनो धाता लक्ष्मीबाल लक्ष्मणाग्रजः धात्रीपति रमेयात्मा चंद्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटिमन्मथ सौंदर्यो जगन्मोहन विग्रहः मंदस्मित तमो गोपो गोपिका परिवेष्टितः पुल्लारविंद नयन चाणुराग्नि मंदस्मित तमो गोपो गोपिका परिवेष्टिनः फुल्लारविंद नयन चाणुराग्निसूदनः इंदीवरदलश्यामो बरिवरावतंसकः मुरलीनिनाहल्लादो दिव्यमालाम्बराश्रयः इंदीवरदलश्यामो बरिवरावतंसकः मुरलीनिनाहल्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रो युगलः शूललाटकः कम्बुग्रीवविशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षा चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथ वैभवः कोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्ति श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियोदैत्य भीकरश्चन्द्रचन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोककीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य भामाजाम्बवती प्रियः मित्रविन्द्यानागनजति लक्ष्मणसमुत्पासितः सुधाकरकुले जातो नन्दप्रबलविक्रमः सर्वो सौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासुरसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिवान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामधुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार हरणं सर्वकारणं गंभीर सर्वभावज्ञ सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्द्रवदनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यगुणातीतः सर्वैश्वर्यप्रदायकः तमोघोषद्वेषी बाणबाहो विखण्डनः विश्वभक्तिप्रदो दिव्य कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च भारतश्चन्दनसारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिवन्दनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्यातबलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षत्रज्ञो ज्ञानदायकः योगरहितपङ्कजाभासो योगमायासमन्वितः नादबिन्दुकलातीतः चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देशान्तरसंस्थितः देन्द्रियमणः प्राणः साक्षिचेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः त्वत्त्रयात्मको व्यक्त
कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवास सदानन्दो विषमूर्तिर्महाप्रभुः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वाज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमङ्गलः विभार्जितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकोशमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतो नन्दो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्ततस्करः गोपालकामिनी जारश्चोरजारशिखामणिः परज्योति पराकाशः परावासः परिस्फुटः अष्टाक्षरो मन्त्रो व्यापको लोकपावनः शतकोटिमहामन्त्र शेखरो देवशेखरः विज्ञान ज्ञानसन्धानस्तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्तागौगनिकृन्दनः अपार करुणासिन्धुर्भगवान् भक्ततत्परः अपार करुणासिन्धुर्भगवान् भक्ततत्परः। इति श्री शम्भुवनतन्त्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रं सम्पूर्णम्। राधे कृष्ण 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 राधे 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 श्याम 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 राधे राधे। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। हामी सबैले गोपाल सहस्रनाम पाठ श्रवण गरेका छौँ। मीठा मीठा प्रवचन र भजन श्रवण गर्नका लागि ईश्वर कृष्ण महाराज युट्युब च्यानललाई अवश्य सब्स्क्राइब गरौँ। सबैभन्दा पहिला प्राप्त गर्न घण्टी दबाउन पनि नबिर्सौँ।